श्रीगुरुभ्यो नमः। अथ तृतीयोऽध्यायः। ॐ नमश्चण्डिकायै। ॐ ऋषिरुवाच निहन्यमानं तत्सैन्यमवलोक्य महासुरः सेनानीश्चिक्षुरः कोपाद्ययौ योद्धृमथाम्बिकाम् स देवी शरवर्षेण ववर्ष समरे सुरः यथा मेरुगिरेः शृङ्गन्तो यवर्षेण तोयतः तस्य छित्त्वा ततो देवी लीलयैव शरोत्करान् जघान तुरगान् बाणैर्यन्तारम् चैव वाजिनाम् चिच्छेद च धनुः सद्योध्वजम् चाति समुच्छ्रितम् विव्याध चैव गात्रेषु छिन्न धन्वानमाशुगैः सच्छिन्न धन्वा विरथो हताश्वो हतसारथिः अभ्यधावत ताम् देवीम् खड्गचर्मधरोऽसुरः सिंहमाहत्य खड्गेन तीक्ष्णधारेण मूर्धनि आजघान भुजे सव्ये देवीमप्यतिवेगवान् तस्याः खड्गो भुजम् प्राप्य बभाल नृपनन्दन ततो जग्राह शूलम् स कोपादरुणलोचनः चिक्षेप च ततस्तत्तु भद्रकाल्याम् महासुरः जाज्वल्यमानम् तेजोभिरविबिम्बमिवाम्बरात् दृष्ट्वा तदा पतच्छूलम् देवी शूलममुञ्चत तेन तच्च दधानीतम् शूलम् स च महासुरः हते तस्मिन् महावीर्ये महिषस्य च मूपतौ आजगाम गजारूढश्चामरस्त्रिदशार्दनः सोऽपि शक्तिम् मुमोचाथ देव्यास्तामम्बिकाधृतम् हुङ्काराभिहताम् भूमौ पातयामास निष्प्रभाम् भग्नाम् शक्तिम् निपतिताम् दृष्ट्वा क्रोधसमन्वितः चिक्षेप चामरः शूलम् बाणैस्तदपि साक्षिणत् ततः सिंहः समुत्पत्य गजकुम्भान्तरे स्थितः बाहुयुद्धेन युयुधे तेनोच्चैस्त्रिदशारिणा युध्यमानौ ततस्तौ तु तस्मान्नागाम् महीम् गतौ युयुधातेति संरब्धौ प्रहारैरतिदारुणैः ततो वेगात् खमुत्पत्य निपत्य च मृगारिणा करप्रहारेण शिरश्चामरस्य पृथक् कृतम् उदग्रश्चरणे देव्या शिलावृक्षादिभिर्हतः दन्तमुष्टितलैश्चैव करालश्च निपातितः देवी क्रुद्धा गदापातैश्चूर्णयामास चोद्धतम् बाष्कलम् भिन्दिपालेन बाणैस्ताम्रम् तथान्धकम् उग्रास्यमुग्रवीर्यम् च तथैव च महाहनम् त्रिनेत्रा च त्रिशूलेन जघान परमेश्वरी बिडालस्यासि नागायात् पातयामास वै शिरः दुर्धरम् दुर्मुखम् चोभौ शरैर्निन्येयमक्षयम्